प्रिय भक्तों, आज हम आपको शनिदेव भगवान जी का एक ऐसा दिव्य चमत्कारी मंत्र बताने वाले हैं जिसका रोजाना जाप या श्रवण करने से आपके जीवन में सुख शांति आएगी, आपके सभी कष्ट दूर हो जाएंगे और जीवन में धन वर्षा होगी। बस आपको इस मंत्र का जाप या श्रवण रोजाना 108 बार सच्चे मन से कर लेना है, क्योंकि इस महामंत्र से आप वह सब कुछ पा सकते हैं जिसकी आप मनोकामना करते हैं। जो व्यक्ति नियम का पक्का होता है, खासकर वह व्यक्ति शनिदेव का काफी प्रिय होता है। इसलिए अगर आप नियम के पक्के होकर अपने सभी कर्मों को करेंगे तो आप अपने सारे कर्मों में जरूर सफल हो पाएंगे। खासकर आज शनिवार का दिन शनि महाराज की कृपा पाने के लिए काफी उत्तम माना जाता है। तो भक्तों, शनि देव जी के इस मंत्र का 108 बार जाप या श्रवण कर लेते हैं। बस आप इसे अपने फोन पर चला लें और ध्यान रखें कि इसे पूरा 108 बार जरूर सुने। अगर इससे भी ज्यादा कर सकते हैं तो वीडियो को दोबारा से चलाकर जरूर सुने और अगर वीडियो पसंद आए तो इसे दिल से लाइक करके हमारे चैनल को सब्सक्राइब करना ना भूलें। साथ ही शनिदेव जी की असीम कृपा पाने के लिए कमेंट बॉक्स में जय शनिदेव जी जरूर लिखें। भक्तों, मंत्र इस प्रकार है। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति। तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः। अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभत्ससारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः। प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबीभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अप्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः अन्यापि वर्णभुव गच्छति। तस्य पर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्च सारतः। अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः। अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभस्सरतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवादः। बिभश्चसारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः। वैदूर्यकान्तिरमलः प्रजनं बाणतसि कुसुमा वर्णबिभश्चसारतः अन्यापि वर्णभुव गच्छति तस्य वर्णाभिसूर्यात्मजः अभ्यतीति मुनिप्रवदः।